श्रीवट सावित्री स्तोत्रम्। ओम सावित्री देव्यै नमः। शुद्धस्फटिकसङ्कासां सावित्रीं रुचिराननां पद्मासनां राजपुत्रीं वीणापुस्तकधारिणीं त्रैलोक्यसुन्दरीं ध्यायेत् दिव्याभरणभूषितां नवयौवनभूषाढ्यां पक्वबिम्बाधरां शुभां पद्मपत्रसमासीनं ब्रह्माणं च चतुर्मुखम् उपवीतधरं देवं साक्षसूत्रकमण्डलुं वामोत्सङ्गता तस्य सावित्री ब्रह्मणः प्रिया आदित्यवर्णां धर्मज्ञां साक्षमालाकरां तथा धर्मराजं पितृपतिं भूतानां कर्मसाक्षिणां कालदण्डधरं देवं महिषारूढमेव च चिन्तयामि च देवेशं सर्वप्राणिहिताय वै वीणां दधानां देवर्षि नारदं चिन्तयाम्यहं सावित्री ब्रह्मगायत्री सर्वदा प्रियभाषिणी तेन सत्येन मां पाहि दुःखसंसारसागरात् त्वं गौरी त्वं सची लक्ष्मीस्त्वं प्रभा चण्डमण्डले त्वमेव च जगन्मातस्त्वमुद्धरवरानने सावित्री च प्रसावित्री सततं ब्रह्मणः प्रिये पूजितासि द्विजैः सर्वैः स्त्रीभिर्मुनिगणैस्तथा त्रिसन्ध्यां देवी भूतानां वन्दनीयां सुशोभने मया दत्ता च पूजेयं त्वं गृहाण नमोऽस्तु ते। श्रीपितृस्तोत्रम्। जाबालिरुवाच गुरुन्वद महाभाग वेदव्यास जगद्गुरु गुरूणां तारतम्यं च कस्मात् किं फलमुच्यते। व्यास उवाच माता पिता गुरुः श्रेयान् ज्येष्ठभ्राता पितामह श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः पितुर्ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजश्वशा पितुः श्वशा जनन्याश्च श्वशा गुरुजना स्मृताः पत्न्यः पितामहादीनां तथैव गुरवः स्मृताः एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः पिता धर्मः पिता स्वर्गः पिता हि परमं तपः पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवता पिता यस्य क्वचिद्दृष्टो न तस्य कस्यचित् गतिः जपो दानं तपो होमः स्नानं तीर्थक्रिया विधिः वृथैव तस्य सर्वाणि कर्माण्यानानि कानिचित् करोति सर्वदेवेशं पितरं चानुतप्ययः अनुतापः पितुस्तीव्रं विषं दहति यं सुतं जपादिविफलं तत्र दग्धशीत्युक्तबीजवत् पित्रार्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः तेनाननुमतोऽप्येवं कुर्वन्नेवावशीदति यन्नातु पितरं यस्तु कियत्पुण्यं च कारयेत् स तत्पुण्यफलं कोटि गुणमाप्नोति संशयं शृण्वक्षे पितुः स्तोत्रं विष्णवे ब्रह्मणोदितं नाभिपद्मोद्भवो येन तुष्टाव पितरं शतं। ब्रह्मोवाच ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदाशुतोषाय शिवरूपाय ते नमः सदा पराधशमने सुखाय सुगदाय च
दुर्लभं मानुषमिदं येन लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः। तीर्थस्नानतपोहोम जपादि यस्य दर्शनं महागुरुस्य गुरवे तस्मै पित्रे नमो नमः। यस्य प्रमाणस्तवनात् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः। इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः। प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञातादिवाञ्छितं। नानापकर्म कृत्वापि यः स्तौति पितरं सुतः सध्रुवं प्रविधायैव प्रायश्चित्तं सुखी भवेत्। पितुः प्रीतिकरो नित्यं सर्वकर्मण्यथार्हति। ॐ सावित्री देव्यै नमः। शुद्धस्फटिकसङ्काशां सावित्रीं रुचिराननां पद्मासनां राजपुत्रीं वीणापुस्तकधारिणीं त्रैलोक्यसुन्दरीं ध्यायेत् दिव्याभरणभूषितां नवयौवनभूषाढ्यां पक्वबिम्बाधरां शुभां पद्मपत्रसमासीनं ब्रह्माणं च चतुर्मुखम् उपवीतधरं देवं साक्षसूत्रकमण्डलुं वामोत्सङ्गता तस्य सावित्री ब्रह्मणः प्रिया आदित्यवर्णां धर्मज्ञां साक्षमालाकरां तथा धर्मराजं पितृपतिं भूतानां कर्मसाक्षिणां कालदण्डधरं देवं महिषारूढमेव च चिन्तयामि च देवेशं सर्वप्राणिहिताय वै वीणां दधानां देवर्षि नारदं चिन्तयाम्यहं सावित्री ब्रह्मगायत्री सर्वदा प्रियभाषिणी तेन शक्तेन मां पाहि दुःखसंसारसागरात् त्वं गौरी त्वं शची लक्ष्मीस्त्वं प्रभा चण्डमण्डले त्वमेव च जगन्मातस्त्वमुद्धरवरानने सावित्री च प्रसावित्री सततं ब्रह्मणः प्रिये पूजितासि द्विजैः सर्वैः स्त्रीभिर्मुनिगणैस्तथा त्रिसन्ध्यां देवी भूतानां वन्दनीयां सुशोभने मया दत्ता च पूजेयं त्वं गृहाण नमोऽस्तु ते। श्रीपितृस्तोत्रम् जाबालिरुवाच गुरुन्वद महाभाग वेदव्यास जगद्गुरु गुरूणां तारतम्यं च कस्मात् किं फलमुच्यते। व्यास उवाच माता पिता गुरुः श्रेयान् ज्येष्ठभ्राता पितामह श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः पितुर्ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजश्वशा पितुः श्वशा जनन्याश्च श्वशा गुरुजना स्मृताः पत्न्यः पितामहादीनां तथैव गुरवः स्मृताः एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः पिता धर्मः पिता स्वर्गः पिता हि परमं तपः पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवता पिता यस्य क्वचिद्दृष्टो न तस्य कस्यचित् गतिः जपो दानं तपो होमः स्नानं तीर्थक्रिया विधिः वृथैव तस्य सर्वाणि कर्माण्यानानि कानिचित् करोति सर्वदेवेशं पितरं चानुतप्ययः अनुतापः पितुस्तीव्रं विषं दहति यं सुतं जपादि विफलं तत्र
दग्धशीत्युक्तबीजवत् पित्रार्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः तेनाननुमतोऽप्येवं कुर्वन्नेवावशीदति यन्नातु पितरं यस्तु कियत् पुण्यं च कारयेत् स तत्पुण्यफलं कोटि गुणमाप्नोति संशयम् शृण्वक्षे पितुः स्तोत्रं विष्णवे ब्रह्मणोदितं नाभिपद्मोद्भवो येन तुष्टाव पितरं शतम् ब्रह्मोवाच ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदाशुतोषाय शिवरूपाय ते नमः सदापराधशमने सुखाय सुगदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः तीर्थस्नानतपोहोम जपादि यस्य दर्शनं महागुरुस्य गुरवे तस्मै पित्रे नमो नमः यस्य प्रमाणस्तवनात् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञातादिवाञ्छितं नानापकर्म कृत्वापि यः स्तौति पितरं सुतः सध्रुवं प्रविधायैव प्रायश्चित्तं सुखी भवेत् पितुः प्रीतिकरो नित्यं सर्वकर्मण्यथार्हति। ॐ सावित्री देव्यै नमः। शुद्धस्फटिकसङ्कासां सावित्रीं रुचिराननां पद्मासनां राजपुत्रीं वीणापुस्तकधारिणीं त्रैलोक्यसुन्दरीं ध्यायेत् दिव्याभरणभूषितां नवयौवनभूषाढ्यां पक्वबिम्बाधरां शुभां पद्मपत्रसमासीनं ब्रह्माणं च चतुर्मुखम् उपवीतधरं देवं साक्षसूत्रकमण्डलुं वामोत्सङ्गता तस्य सावित्री ब्रह्मणः प्रिया आदित्यवर्णां धर्मज्ञां साक्षमालाकरां तथा धर्मराजं पितृपतिं भूतानां कर्मसाक्षिणां कालदण्डधरं देवं महिषारूढमेव च चिन्तयामि च देवेशं सर्वप्राणिहिताय वै वीणां दधानां देवर्षि नारदं चिन्तयाम्यहं सावित्री ब्रह्मगायत्री सर्वदा प्रियभाषिणी तेन शक्तेन मां पाहि दुःखसंसारसागरात् त्वं गौरी त्वं सची लक्ष्मीस्त्वं प्रभा चण्डमण्डले त्वमेव च जगन्मातस्त्वमुद्धरवरानने सावित्री च प्रसावित्री सततं ब्रह्मणः प्रिये पूजितासि द्विजैः सर्वैः स्त्रीभिर्मुनिगणैस्तथा त्रिसन्ध्यां देवी भूतानां वन्दनीयां सुशोभने मया दत्ता च पूजेयं त्वं गृहाण नमोऽस्तु ते। श्रीपितृस्तोत्रम् जाबालिरुवाच गुरुन्वद महाभाग वेदव्यास जगद्गुरु गुरूणां तारतम्यं च कस्मात् किं फलमुच्यते। व्यास उवाच माता पिता गुरुः श्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव
तथा मातामहः स्मृतः। पितुर्ज्येष्ठः कनिष्ठस्य भ्राता ज्येष्ठा निजस्वशा। पितुः स्वशा जनन्याश्च स्वशा गुरुजना स्मृताः। पत्न्यः पितामहादीनां तथैव गुरवः स्मृताः। एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः। पिता धर्मः पिता स्वर्गः पिता हि परमं तपः। पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवता। पिता यस्य क्वचिद्दृष्टो न तस्य कस्यचित् गतिः। जपो दानं तपो होमः स्नानं तीर्थक्रिया विधिः। वृथैव तस्य सर्वाणि कर्माण्यानानि कानिचित्। करोति सर्वदेवेशं पितरं चानुतप्ययः। अनुतापः पितुस्तीव्रं विषं दहति यं सुतं। जपादिविफलं तत्र दग्धशीत्युक्तबीजवत्। पित्रार्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः। तेनाननुमतोऽप्येवं कुर्वन्नेवावशीदति। यन्नातु पितरं यस्तु कियत्पुण्यं च कारयेत् स तत्पुण्यफलं कोटिगुणमाप्नोति संशयम्। शृण्वक्षे पितुः स्तोत्रं विष्णवे ब्रह्मणोदितं। नाभिपद्मोद्भवो येन तुष्टाव पितरं शतम्। ब्रह्मोवाच ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च। सुखदाय प्रसन्नाय सुप्रीताय महात्मने। सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने। सर्वतीर्थावलोकाय करुणासागराय च नमः। सदाशुतोषाय शिवरूपाय ते नमः। सदापराधशमने सुखाय सुखदाय च। दुर्लभं मानुषमिदं येन लब्धं मया वपुः। संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः। तीर्थस्नानतपोहोम जपादि यस्य दर्शनं। महागुरुस्य गुरवे तस्मै पित्रे नमो नमः। यस्य प्रमाणस्तवनात् कोटिशः पितृतर्पणम्। अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः। इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः। प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञातादिवाञ्छितं। नानापकर्म कृत्वापि यः स्तौति पितरं सुतः सध्रुवं प्रविधायैव प्रायश्चित्तं सुखी भवेत्। पितुः प्रीतिकरो नित्यं सर्वकर्मण्यथार्हति। ॐ सावित्री देव्यै नमः। शुद्धस्फटिकसङ्काशां सावित्रीं रुचिराननां पद्मासनां राजपुत्रीं वीणापुस्तकधारिणीं त्रैलोक्यसुन्दरीं ध्यायेत् दिव्याभरणभूषितां। नवयौवनभूषाढ्यां पक्वबिम्बाधरां शुभां। पद्मपत्रसमासीनं ब्रह्माणं च चतुर्मुखम् उपवीतधरं देवं साक्षसूत्रकमण्डलुं। वामोत्सङ्गता तस्य सावित्री ब्रह्मणः प्रिया। आदित्यवर्णां धर्मज्ञां साक्षमालाकरां तथा धर्मराजं पितृपतिं भूतानां कर्मसाक्षिणां। कालदण्डधरं देवं महिषारूढमेव च चिन्तयामि च देवेशं सर्वप्राणिहिताय वै। वीणां दधानां देवर्षि नारदं चिन्तयाम्यहं। सावित्री ब्रह्मगायत्री सर्वदा प्रियभाषिणी। तेन सत्येन मां पाहि
दुःखसंसारसागरात्। त्वं गौरी त्वं शची लक्ष्मीस्त्वं प्रभा चण्डमण्डले। त्वमेव च जगन्मातस्त्वमुद्धरवरानने। सावित्री च प्रसावित्री सततं ब्रह्मणः प्रिये। पूजितासि द्विजैः सर्वैः स्त्रीभिर्मुनिगणैस्तथा। त्रिसन्ध्यां देवी भूतानां वन्दनीयां सुशोभने। मया दत्ता च पूजेयं त्वं गृहाण नमोऽस्तु ते। श्रीपितृस्तोत्रम्। जाबालिरुवाच गुरुन्वद महाभाग वेदव्यास जगद्गुरु। गुरूणां तारतम्यञ्च कस्मात् किं फलमुच्यते। व्यास उवाच माता पिता गुरुः श्रेयान् ज्येष्ठभ्राता पितामहः। श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः। पितुर्ज्येष्ठः कनिष्ठस्य भ्राता ज्येष्ठा निजश्वशा। पितुः श्वशा जनन्याश्च श्वशा गुरुजना स्मृताः। पत्न्यः पितामहादीनां तथैव गुरवः स्मृताः। एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः। पिता धर्मः पिता स्वर्गः पिता हि परमं तपः। पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवता। पिता यस्य क्वचिद्दृष्टो न तस्य कस्यचित् गतिः। जपो दानं तपो होमः स्नानं तीर्थक्रिया विधिः। वृथैव तस्य सर्वाणि कर्माण्यानानि कानिचित्। करोति सर्वदेवेशं पितरं चानुतप्ययः। अनुतापः पितुस्तीव्रं विषं दहति यं सुतं। जपादिविफलं तत्र दग्धशीत्युक्तबीजवत्। पित्रर्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः। तेनाननुमतोऽप्येवं कुर्वन्नेवावशीदति। यन्नातु पितरं यस्तु कियत्पुण्यं च कारयेत्। स तत्पुण्यफलं कोटि गुणमाप्नोति संशयम्। शृणु वक्षे पितुः स्तोत्रं विष्णवे ब्रह्मणोदितं। नाभिपद्मोद्भवो येन तुष्टाव पितरं शतम्। ब्रह्मोवाच ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च। सुखदाय प्रसन्नाय सुप्रीताय महात्मने। सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने। सर्वतीर्थावलोकाय करुणासागराय च नमः। सदा सुतोषाय शिवरूपाय ते नमः। सदा पराधशमने सुखाय सुगदाय च। दुर्लभं मानुषमिदं येन लब्धं मया वपुः। संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः। तीर्थस्नानतपोहोम जपादि यस्य दर्शनं। महागुरुस्य गुरवे तस्मै पित्रे नमो नमः। यस्य प्रमाणस्तवनात् कोटिशः पितृतर्पणम्। अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः। इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः। प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञातादिवाञ्छितं। नानापकर्म कृत्वापि यः स्तौति पितरं सुतः सध्रुवं प्रविधायैव प्रायश्चित्तं सुखी भवेत्। पितुः प्रीतिकरो नित्यं सर्वकर्मण्यथार्हति। ॐ सावित्री देव्यै नमः। शुद्धस्फटिकसङ्काशां सावित्रीं रुचिराननां पद्मासनां राजपुत्रीं वीणापुस्तकधारिणीं त्रैलोक्यसुन्दरीं ध्यायेत्
दिव्याभरणभूषितां नवयौवनभूषाढ्यां पक्वबिम्बाधरां शुभां पद्मपत्रसमासीनं ब्रह्माणं च चतुर्मुखम् उपवीतधरं देवं साक्षसूत्रकमण्डलुं वामोत्सङ्गता तस्य सावित्री ब्रह्मणः प्रिया आदित्यवर्णां धर्मज्ञां साक्षमालाकरां तथा धर्मराजं पितृपतिं भूतानां कर्मसाक्षिणां कालदण्डधरं देवं महिषारूढमेव च चिन्तयामि च देवेशं सर्वप्राणिहिताय वै वीणां दधानां देवर्षि नारदं चिन्तयाम्यहं सावित्री ब्रह्मगायत्री सर्वदा प्रियभाषिणी तेन सत्येन मां पाहि दुःखसंसारसागरात् त्वं गौरी त्वं शची लक्ष्मीस्त्वं प्रभा चण्डमण्डले त्वमेव च जगन्मातस्त्वमुद्धरवरानने सावित्री च प्रसावित्री सततं ब्रह्मणः प्रिये पूजितासि द्विजैः सर्वैः स्त्रीभिर्मुनिगणैस्तथा त्रिसन्ध्यां देवी भूतानां वन्दनीयां सुशोभने मया दत्ता च पूजेयं त्वं गृहाण नमोऽस्तु ते। श्रीपितृस्तोत्रम् जाबालिरुवाच गुरुन्वद महाभाग वेदव्यास जगद्गुरु गुरूणां तारतम्यं च कस्मात् किं फलमुच्यते। व्यास उवाच माता पिता गुरुः श्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः पितुर्ज्येष्ठः कनिष्ठस्य भ्राता ज्येष्ठा निजश्वशा पितुः श्वशा जनन्याश्च श्वशा गुरुजना स्मृताः पत्न्यः पितामहादीनां तथैव गुरवः स्मृताः एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः पिता धर्मः पिता स्वर्गः पिता हि परमं तपः पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवता पिता यस्य क्वचिद्दृष्टो न तस्य कस्यचित् गतिः जपो दानं तपो होमः स्नानं तीर्थक्रिया विधिः वृथैव तस्य सर्वाणि कर्माण्यानानि कानिचित् करोति सर्वदेवेशं पितरं चानुतप्ययः अनुतापः पितुस्तीव्रं विषं दहति यं सुतं जपादिविफलं तत्र दग्धशीत्युक्तबीजवत् पित्रार्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः तेनाननुमतोऽप्येवं कुर्वन्नेवावशीदति यन्नातु पितरं यस्तु कियत्पुण्यं च कारयेत् स तत्पुण्यफलं कोटि गुणमाप्नोति संशयम् शृणु वक्षे पितुः स्तोत्रं विष्णवे ब्रह्मणोदितं नाभिपद्मोद्भवो येन तुष्टाव पितरं शतं। ब्रह्मोवाच ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदाशुतोषाय शिवरूपाय ते नमः सदापराधशमने सुखाय सुगदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः तीर्थस्नानतपोहोम जपादि यस्य दर्शनं महागुरुस्य गुरवे तस्मै पित्रे नमो नमः
यस्य प्रमाणस्तवनात् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः। इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः। प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञातादिवाञ्छितं। नानापकर्म कृत्वापि यः स्तौति पितरं सुतः सध्रुवं प्रविधायैव प्रायश्चित्तं सुखी भवेत्। पितुः प्रीतिकरो नित्यं सर्वकर्मण्यथार्हति। ॐ सावित्री देव्यै नमः। शुद्धस्फटिकसङ्काशां सावित्रीं रुचिराननां पद्मासनां राजपुत्रीं वीणापुस्तकधारिणीं त्रैलोक्यसुन्दरीं ध्यायेत् दिव्याभरणभूषितां नवयौवनभूषाढ्यां पक्वबिम्बाधरां शुभां पद्मपत्रसमासीनं ब्रह्माणं च चतुर्मुखम् उपवीतधरं देवं साक्षसूत्रकमण्डलुं वामोत्सङ्गता तस्य सावित्री ब्रह्मणः प्रिया आदित्यवर्णां धर्मज्ञां साक्षमालाकरां तथा धर्मराजं पितृपतिं भूतानां कर्मसाक्षिणां कालदण्डधरं देवं महिषारूढमेव च चिन्तयामि च देवेशं सर्वप्राणिहिताय वै वीणां दधानां देवर्षि नारदं चिन्तयाम्यहं सावित्री ब्रह्मगायत्री सर्वदा प्रियभाषिणी तेन सत्येन मां पाहि दुःखसंसारसागरात् त्वं गौरी त्वं सची लक्ष्मीस्त्वं प्रभा चण्डमण्डले त्वमेव च जगन्मातस्त्वमुद्धरवरानने सावित्री च प्रसावित्री सततं ब्रह्मणः प्रिये पूजितासि द्विजैः सर्वैः स्त्रीभिर्मुनिगणैस्तथा त्रिसन्ध्यां देवी भूतानां वन्दनीयां सुशोभने मया दत्ता च पूजेयं त्वं गृहाण नमोऽस्तु ते। श्रीपितृस्तोत्रम् जाबालिरुवाच गुरुन्वद महाभाग वेदव्यास जगद्गुरु गुरूणां तारतम्यं च कस्मात् किं फलमुच्यते। व्यास उवाच माता पिता गुरुः श्रेयान् ज्येष्ठभ्राता पितामह श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः पितुर्ज्येष्ठः कनिष्ठस्य भ्राता ज्येष्ठा निजश्वशा पितुः श्वशा जनन्याश्च श्वशा गुरुजना स्मृताः पत्न्यः पितामहादीनां तथैव गुरवः स्मृताः एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः पिता धर्मः पिता स्वर्गः पिता हि परमं तपः पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवता पिता यस्य क्वचिद्दृष्टो न तस्य कस्यचित् गतिः जपो दानं तपो होमः स्नानं तीर्थक्रिया विधिः वृथैव तस्य सर्वाणि कर्माण्यानानि कानिचित् करोति सर्वदेवेशं पितरं चानुतप्ययः अनुतापः पितुस्तीव्रं विषं दहति यं सुतं जपादिविफलं तत्र दग्धशीत्युक्तबीजवत् पित्रार्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः तेनाननुमतोऽप्येवं कुर्वन्नेवावशीदति यन्नातु पितरं यस्तु कियत् पुण्यं च कारयेत् स तत्पुण्यफलं कोटि
गुणमाप्नोति संशयम् शृण्वक्षे पितुः स्तोत्रम् विष्णवे ब्रह्मणोदितं नाभिपद्मोद्भवो येन तुष्टाव पितरं शतं। ब्रह्मोवाच ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदाशुतोषाय शिवरूपाय ते नमः सदापराधशमने सुखाय सुगदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः तीर्थस्नानतपोहोम जपादि यस्य दर्शनं महागुरुस्य गुरवे तस्मै पित्रे नमो नमः यस्य प्रमाणस्तवनात् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञातादिवाञ्छितं नानापकर्म कृत्वापि यः स्तौति पितरं सुतः सध्रुवं प्रविधायैव प्रायश्चित्तं सुखी भवेत् पितुः प्रीतिकरो नित्यं सर्वकर्मण्यथार्हति। ॐ सावित्री देव्यै नमः। शुद्धस्फटिकसङ्काशां सावित्रीं रुचिराननां पद्मासनां राजपुत्रीं वीणापुस्तकधारिणीं त्रैलोक्यसुन्दरीं ध्यायेत् दिव्याभरणभूषितां नवयौवनभूषाढ्यां पक्वबिम्बाधरां शुभां पद्मपत्रसमासीनं ब्रह्माणं च चतुर्मुखम् उपवीतधरं देवं साक्षसूत्रकमण्डलुं वामोत्सङ्गता तस्य सावित्री ब्रह्मणः प्रिया आदित्यवर्णां धर्मज्ञां साक्षमालाकरां तथा धर्मराजं पितृपतिं भूतानां कर्मसाक्षिणां कालदण्डधरं देवं महिषारूढमेव च चिन्तयामि च देवेशं सर्वप्राणिहिताय वै वीणां दधानां देवर्षि नारदं चिन्तयाम्यहं सावित्री ब्रह्मगायत्री सर्वदा प्रियभाषिणी तेन शक्तेन मां पाहि दुःखसंसारसागरात् त्वं गौरी त्वं शची लक्ष्मीस्त्वं प्रभा चण्डमण्डले त्वमेव च जगन्मातस्त्वमुद्धरवरानने सावित्री च प्रसावित्री सततं ब्रह्मणः प्रिये पूजितासि द्विजैः सर्वैः स्त्रीभिर्मुनिगणैस्तथा त्रिसन्ध्यां देवी भूतानां वन्दनीयां सुशोभने मया दत्ता च पूजेयं त्वं गृहाण नमोऽस्तु ते। श्रीपितृस्तोत्रम् जाबालिरुवाच गुरुन्वद महाभाग वेदव्यास जगद्गुरु गुरूणां तारतम्यं च कस्मात् किं फलमुच्यते। व्यास उवाच माता पिता गुरुः श्रेयान् ज्येष्ठभ्राता पितामह श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः पितुर्ज्येष्ठः कनिष्ठस्य भ्राता ज्येष्ठा निजश्वशा पितुः स्वशा जनन्याश्च स्वशा गुरुजना स्मृताः पत्न्यः पितामहादीनां तथैव गुरवः स्मृता
एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः। पिता धर्मः पिता स्वर्गः पिता हि परमं तपः। पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवता। पिता यस्य क्वचिद्दृष्टो न तस्य कस्यचित् गतिः। जपो दानं तपो होमः स्नानं तीर्थक्रिया विधिः। वृथैव तस्य सर्वाणि कर्माण्यानानि कानिचित्। करोति सर्वदेवेशं पितरं चानुतप्ययः। अनुतापः पितुस्तीव्रं विषं दहति यं सुतं। जपादि विफलं तत्र दग्धशिप्त्युक्तबीजवत्। पित्रार्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः। तेनाननुमतोऽप्येवं कुर्वन्नेवावसीदति। यन्नातु पितरं यस्तु कियत् पुण्यं च कारयेत् स तत्पुण्यफलं कोटि गुणमाप्नोति संशयम्। शृणु वक्षे पितुः स्तोत्रं विष्णवे ब्रह्मणोदितं। नाभिपद्मोद्भवो येन तुष्टाव पितरं शतं। ब्रह्मोवाच ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः। सदाशुतोषाय शिवरूपाय ते नमः। सदापराधशमने सुखाय सुगदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः। संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः। तीर्थस्नानतपोहोम जपादि यस्य दर्शनं महागुरुस्य गुरवे तस्मै पित्रे नमो नमः। यस्य प्रमाणस्तवनात् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः। इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः। प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञातादिवाञ्छितं। नानापकर्म कृत्वापि यः स्तौति पितरं सुतः सध्रुवं प्रविधायैव प्रायश्चित्तं सुखी भवेत्। पितुः प्रीतिकरो नित्यं सर्वकर्मण्यथार्हति।